प्राकृतधर्मानाश्रयम् अप्राकृतनिखिलधर्मरूपमिति निगमप्रतिपाद्यं यत् तच्छुद्धं साकृतिस्थौ विदुषामपि सम्प्रत्यविषयस्तस्य माहात्म्यं समभूद्भुवि दयया निजमाहात्म्यं करिष्यन् प्रकटं हरिः वाण्या यदा तदा स्वास्यं प्रादुर्भूतं चकारहि तदुक्तम् अपि दुर्बोधम् सुबोधं स्याद्यथा तथा तन्नामाष्टोत्तरशतं प्रवक्ष्याम्यखिलाद्य ऋषिरग्निकुमारस्तु नाम्नां छन्दो जगत्यसौ श्रीकृष्णस्यं देवता च बीजं कारुणिको प्रभु विनियोगो प्रतिबन्धविनाशने कृष्णाधरामृतास्वाद सिद्धिरत्र न संशयः आनन्दः परमानन्दः श्रीकृष्णस्य कृपानिधिः दैवोद्धारप्रयत्नात्मा स्मृतिमात्रार्तिनाशनः श्रीभागवत गूढार्थ प्रकाशन परायण साकार ब्रह्मवादैक स्थापको वेदपारगः मायावाद निराकर्ता सर्ववादी निरासकृत् भक्तिमार्गाब्जमार्तण्डः अङ्गीकृत्यैव गोपीश वल्लभीकृतमानवः अङ्गीकृतो समर्यादो महाकारुणिको विभुः अदेयदानदक्षश्च महोदारचरित्रवान् प्राकृतानुकृतिव्याज मोहितासुरमानुषः वैश्वानरो वल्लभाख्यः सद्रुपो हितकृत्सतां जनशिक्षा कृते कृष्ण भक्तिकृन्निखिलेष्टदः सर्वलक्षणसम्पन्नः श्रीकृष्णज्ञानदो गुरुः स्वानन्दतुन्दिलः विलोचनः कृपादृग्वृष्टिसंहृष्ट दासदासी प्रियः पतिः रोषदृक्पातसंतुष्ट भक्तद्विग्भक्तसेवितः सुखसेव्यो दुराराध्यो दुर्लभाङ्घ्रिसरोरुहः उग्रप्रतापो वाक्सीदु शेषसेवकः श्रीभागवत पीयूष समुद्रमथनक्षमः तत्सारभूतरासस्त्री भावपूरितविग्रहः सान्निध्यमात्रदत्त श्री कृष्णप्रेमा विमुक्तिदः रासलीलैकतात्पर्यः कृपयैतत्कथाप्रदः विरहानुभवैकार्थ सर्वत्यागोपदेशकः भक्त्याचारोपदेष्टा च कर्ममार्गप्रवर्तकः
प्रयासार्थकृताशेष साधन सर्वशक्तिदृक् भुवि भक्ति प्रचारैक कृते स्वान्वयकृत्पिता स्ववंशे स्थापिता शेष स्वमाहात्म्य स्वयापः पतिव्रता पतिपार लौकिकैः कदानकृत् निगूढहृदयोऽनन्या भक्तेषु ज्ञापिताशयः उपासनादिमार्गाति मुक्तमोहनिवारकः भक्तिमार्गे सर्वमार्गे वैलक्षण्यानुभूतिकृत् पृथक् शरणमार्गोपदेष्टा श्रीकृष्णहार्दवे प्रतिक्षण निकुञ्जस्थ लीलारससुपूरितः तत्कथाक्षिप्तचित्तस्तत् विस्मृतान्यो व्रजप्रियः प्रियव्रज स्थितिपुष्टि लीलाकर्तारः प्रियः भक्तेच्छापूरकः सर्वा ज्ञातलीलोतिमोहनः सर्वासक्तो भक्तमात्रा सक्तः पतितपावनः स्वयशोगानसंरष्ट हृदयाम्भोजविष्टरः यशः पीयूषलहरी प्लावितान्यरसः परः लीलामृतरसार्द्रार्द्री कृताखिल शरीरभृत् गोवर्धनस्थित्युत्साह तल्लीला प्रेमपूरितः यज्ञभोक्ता यज्ञकर्ता चतुर्वर्गविशारदः सत्य प्रतिज्ञस्त्रिगुणा तीतो नयविशारदः स्वकीर्तिवर्धनस्तत्त्व सूत्रभाष्यप्रदर्शकः मायावादाख्यतुलाग्नि ब्रह्मवादनिरूपकः अप्राकृताखिलाकल्प भूषितः सहजस्मितः त्रिलोकीभूषणं भूमि भाग्यं सहजसुन्दरः अशेषभक्तसम्प्रार्थ्य चरणाब्जरजोदनः इत्यानन्दनिधे प्रोक्तं नाम्नाम् अष्टोत्तरं शतम् श्रद्धाविशुद्धबुद्धिर्यः पठत्यनुदिनं जनः सतदेकमनासिद्धिम् उक्तां प्राप्नोत्यसंशयः तदप्राप्तौ वृथा मोक्षः तदाप्तौ तद्गतार्थता अतः सर्वोत्तमं स्तोत्रं जप्यं कृष्णरसार्थिभिः जप्यं कृष्णरसार्थिभिः जप्यं कृष्णरसार्थिभिः इति श्रीमदग्निकुमार प्रोक्तं श्री सर्वोत्तमस्तोत्रं सम्पूर्णम्।